श्री राम कृष्ण श्री राम कृष्ण श्री राम कृष्ण नमो नमः। स्मरे नित्यं यः रामकृष्णम् अनन्तफलदायकम् लभेद अनायासेन निश्चताखण्डमङ्गलम्। नित्यं मनसि भावयत् यः श्रीरामकृष्णमुखपङ्कजम् जयलाभो भवेत् तस्य सिद्धिश्च जायते ध्रुवम्। श्रीराम कृष्ण राम कृष्ण राम कृष्ण नमो नमः। दुर्दैवं खण्डितं रामकृष्ण नाम प्रसादतः जगत्स्वामी सुखप्रदः सत्यं नित्यं भवति हि सः। अधमाधमं पतितापतितं रक्षयेत् यन्नाम महिमा सैव श्रीरामकृष्णो नित्यः शुद्धः सुमङ्गलः। श्रीरामकृष्ण रामकृष्ण रामकृष्ण नमो नमः। ध्यानरूपम् अनुपमम् श्रीरामकृष्णमुखारविन्दम् भावको भवति धन्यो विमुक्तश्च सदा प्रीतः। विवादे विपदि चैव विषादे शत्रुसङ्कटे स्मारको रामकृष्ण नाम मुक्तो भवेत् सदा ध्रुवम्। श्रीराम कृष्ण राम कृष्ण राम कृष्ण नमो नमः। यो नित्यानित्यविचारयुक्तः अहं मुक्तो जितेन्द्रियः स दिव्ययानं समारुह्य रामकृष्णलोकाधिरोहति। सदा सत्ये प्रतिष्ठितः परो धर्मं सहिष्णुः यः समुक्तश्च सुखी लोके अन्ते चाप्नोति सुखममृतम्। श्रीराम कृष्ण राम कृष्ण राम कृष्ण नमो नमः।